प्रतिपवदन पीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रस्फुटमुखं यदालोक्याशङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिवृषति हस्तेन झटिति अमूते वक्षोजौ अमृतरसमाणिक्यकुलुपौ न सन्देहस्पन्दो नखपतिपताके मनसि नः इमं तौ तौ यस्मात् अविदितवधूसङ्गरसिकौ कुमारावद्यापि विरलवदनक्रौञ्चदळनौ अहत्यं वस्तं वेरमतनुजकुम्भप्रकृतिभिः समारब्धां मुक्ता मणिभिरमलां हारलतिकां कुजा भोगो बिम्बाधर रुचिभिः अन्तश्शबलितां यतः कयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुः आस्वाद्यत वयत् कवीनां प्रौढानां भजति कमनीयः कवयिता अरक्रोधज्वाला वलिभिरमणीर्हेण वपुषा गभीरेणेनाभि सरसिकृतसङ्गो मनसि जः समुद्रस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानुषे मध्ये किञ्चित् जननि तव यद्भाति सुधियाम् विमर्दादन्योन्यं कुजकलशयोरन्तरगतम् तनुभूतं व्योमा प्रविशति वनाभिं कुहरिणीं स्थिरो गङ्गा कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलाकारं किमपि तव नाभिर्गिरिसुते विरद्वारं सिद्धेः गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो न मन्मुक्ते नारी तिलकशनकैर्सृत्य इव चिरन्ते मध्यस्य गृहीततटीतीरतरुणा समावस्थास्तेनो भवतु कुशलं शैलतनये कुजौ सद्यः स्वेद्यत्तटघटितकूर्पासविदुरौ दशन्तौ दोर्मूले कनककलशाभौ कलयता तव